प्रस्तुत है महाकवि कालिदास प्रणीतम मेघदूतम। पूर्व मेघ। कश्चित् कांता विरह गुण स्वाधिकारात् प्रमत्तः शापेनास्तंगमितमहिमा वर्षभोग्येन भर्तुः यक्षचक्रे जनकतनया स्नानपुण्योदकेषु स्निग्धछायातरसु वसतिं रामगिर्याश्रमेषु तस्मिन्नद्रौ कतिचिद् बलाभिप्रयुक्तः स कामी नीत्वा मासान् कनकवलयभ्रंशरिक्तप्रकोष्ठः आषाढस्य प्रथमदिवसे मेघमाश्लिष्टसानुं वप्रक्रीडापरिणतगजप्रेक्षणीयं ददर्श तस्य स्थित्वा कथमपि पुरः कौतुकाधानहेतोः अन्तर्बाष्पं चिरमनुचरो राजराजस्य दध्यौ मेघालोके भवति सुखिनोऽप्यन्यथा वृत्तिचेतः कण्ठाश्लेषप्रणयिनी जने किं पुनर्दूरसंस्थे प्रत्यासन्ने नभसि दयता जीवितालम्बनार्थी जीमूतेन स्वकुशलमयीं हारिष्यन् प्रवृत्तिं स प्रत्यग्रे कुसमयी कल्पितार्घाय तस्मै प्रीतः प्रीतिप्रमुखवचनं स्वागतं व्याजहार धूमज्योतिः सलिलमरुतां सन्निपातः क्व मेघः सन्देशार्थः क्व पटुकर्णैः प्राणिभिः प्रापणीयः इत्युक्त्योक्त्यादपरिणयन् ययाचे कामार्ता हि प्रकृतिकृपणाश्चेतनाचेतनेषु जातं वंशे भुवन विदते पुष्करावर्तकानां जानामि त्वां प्रकृतिपुरुषं कामरूपं मघोनः तेनाथित्वं त्वयि विधिवशात् दूरबन्धुर्गतोऽहं याञ्चामोघा परमधिगुणे नाधमे लब्धकामा सन्तप्तानां त्वमसि शरणं तत्पयोदप्रियायाः सन्देशं मे हरधनपति क्रोधविश्लेषितस्य गन्तव्या ते वसतिरलका नाम यक्षेश्वराणां बाह्योद्यानस्थितहरिश्चन्द्रिकाधौतहर्म्या त्वामारूढं पवनपदवीमुद्गृहीतालकान्तः प्रेक्षिष्यन्ते पथिकवनितः प्रत्ययादाश्वसत्यः कः सन्नधे विरहविधुरां त्वयुपेक्षितजायां न स्यादन्योऽप्यहमिव जनो यः पराधीनवृत्तिः तां चावश्यं दिवसगणनातत्परामेकपत्नीम् अव्यापन्यामविहितगर्तिर्द्रक्ष्यसि भ्रातृजायाम् आशाबन्धः कुसुमसदृशं प्रायशो ह्यङ्गनानां सद्यः पाति प्रणयहृदयं विप्रयोगे रुणद्धि मन्दं मन्दं रतिपवनश्चानुकूलो यथा त्वां वामश्चायं नदति मधुरं चातकस्ते सगन्धः गर्भाधानक्षरपरिचयनानुमाबद्धमालः सेविष्यन्ते नयनसुभगं खे भवन्तं बलाकः कर्तुं यच्च प्रभवति महीमुच्छलीन्ध्रामबन्ध्यां तच्छुत्वा ते श्रवणसुभगं गर्जितं मानसोत्कः आकैलासाद्विषकिशलय यच्छेदपाथेयवन्तः सम्पत्स्यन्ते नभसि भवतो राजहंसः सहायः आपृच्छस्व प्रियसखममुं तुङ्गमालिङ्ग्यं शैलं वन्द्य हि पुंसां रघुपतिपदैरङ्कितं मेखलासु काले काले भवति भवतो यस्य संयोगमेत्य स्नेहव्यक्तिश्चिरविरहजं मुञ्चतो बाष्पमुष्णं मार्गं तावच्छृणुः कथयतस्त्वत्प्रयाणानुरूपं सन्देशं मे तदनु जलद श्रोष्यसि श्रोत्रपेयं खिन्नः खिन्नशिखरिषु पदं न्यस्य गन्तासि यत्र क्षीणः क्षीणपरिलघुपयः स्रोतसां चोपभुज्य अद्रे सिंहः हरति पवनः किंस्तुदित्यन्मुखीभिः दृष्टोत्साहश्चकितचकितं मुग्धसिद्धाङ्गनाभिः स्थानादस्मात् सरसनिचुलादुत्पतोदङ्मुखः खं धिङ्गनागानां पति परिहरन् स्थूलहस्तावलेपान् रत्नच्छायाव्यतिकर इव प्रेक्ष्य मे तत्पुरस्तात् वल्मीकाग्रात् प्रभवति धनुष्खण्डमाखण्डलस्य येन श्यामं वपुरत्
स्थितरां कान्तिमापत्यस्ते ते बर्हिणेव स्फुरिततरुरिचिना गोपवेश्य विष्णुः त्वय्या यत्तं कृषिफलमिति भ्रूविलासानभिज्यैः प्रीतिस्निग्धैर्जनपदवधूलोचनैः पीयमानः सद्यः क्षीरोत्कषणसुरभिक्षेत्रमारुह्य मालं किञ्चित् पश्चात् व्रजलघुगतिर्भूय एवोत्तरेण त्वामाशारप्रशमितवनोपप्लवं साधुमूर्धना वक्ष्यत्यध्वश्रमपरिगतं सानुमानाम्रकूटः न क्षुद्रोऽपि प्रथमसुकृतापेक्षया संश्रयाय प्राप्ते मित्रे भवते विमुखः किं पुनर्यस्थथोच्चैः छन्नोपान्तः परिणतफलद्योतिभिः काननाम्रैः त्वय्यारूढे शिखरमचलः स्निग्धवेणीसवर्णे नूनं यास्यात्यमरमिथुनप्रेक्षणीयामवस्थां मध्ये श्यामः स्तन इव भुवः शेषविस्तारपाण्डुः स्थित्वा तस्मिन् वनचरवधूभुक्तकुञ्जे मुहूर्तं तोयोत्सर्गद्रुततरगतिस्तत्परं वर्त्मतीर्णः रेवां द्रक्ष्यस्युपलविषमे विन्ध्यपादे विशीर्णां भक्तिच्छेदैरिव विरचितां भूतिमङ्गे गजस्य तस्यास्तिप्तैर्वनगजमदैर्वासितं वान्तवृष्टिः जम्बूकुञ्जप्रतिहतरयं तोयमादाय गच्छे अन्तः सारं घनतुलयितुं नानिलः शक्ष्यति त्वां रिक्तः सर्वो भवति हि लघुपूर्णता गौरवाय नीपं दृष्ट्वा हरतिकपिशं केसरैरर्धरूढैः आविर्भूतप्रथममुकुलः कन्दलीश्चानुकच्छं जग्ध्वारण्येष्वधिकसुरभिं गन्धमाघ्राय चोर्व्यः सारंगास्ते जलमुमुचः सूचयिष्यन्ति मार्गम् अम्भोबिन्दुगहनचतुरां चातकान् वीक्षमाणः श्रेणीभूतः परिगणनया निर्दिशन्तो बलाकः त्वामासाद्य स्तनितसमये मानयिष्यन्ति सिद्धा शोत्कम्पानि प्रियसहचरी सम्भ्रमालिङ्गितानि उत्पश्यामि तुर्तमपि सखे मत्प्रियार्थं ययाशुः कालक्षेपं ककुभसुरभौ पर्वते पर्वते ते शुक्लापाङ्गैः सजलनयनैः स्वागतीकृत्य केकः प्रत्युद्यातः कथमपि भवान् गन्तुमाशु विवश्येत् पाण्डुच्छायोपवनवृतयः केतकैः सूचिभिन्नैः नीडारम्भैर्गृहबलिभुजामाकुलग्रामचैत्यः त्वय्यासन्ने परिणतफलश्यामजम्बूवनान्तः सम्पत्स्यन्ते कतिपयदिनस्थायि हंसा दशार्णः तेषां दिक्षु प्रथितविदिशा लक्षणां राजधानीं गत्वा सद्य फलमविकलं कामुकत्वस्य लब्धा तीरोपान्तस्नितसुभगं पास्यसि स्वादयस्मात् सभ्रूभङ्गं मुखमिव पयो वेत्रवत्याश्चलोर्मि नीचैराख्यं गिरमधिवसेस्तत्र विश्रामहेतुः त्वत्सम्पर्कात् पुलकितमिव प्रौढपुष्पैः कदम्बैः यं पूर्णस्त्रीरतिपरिमलोद्गारभिर्नगराणाम् उद्यामानि प्रथयति शिलावेश्यभिर्यौवनानि विश्रान्तः सन् व्रजवननदीतीरजातानि सिञ्चन् उद्यानानां नवजलकणैर्यूथिका जालकानि गण्डस्वेदापनयान् रुजाक्लान्तकर्णोत्पलानां छायादानात् क्षणपरिचितः पुष्पवालीमुखानां वक्रः पन्था यदपि भवतः प्रस्थितस्योत्तराशां सौधोत्सङ्गप्रणयविमुखो माश्म भूरिज्जयिन्यः विद्युदामस्फुरितचकितैतस्तपोरङ्गनानां लौलापाङ्गर्यदि न रमसे लोचनैर्वञ्चितोऽसि विचिक्षोभस्तनितविहश्रेणिकाञ्चीगुणायाः संसरपन्त्याः स्खलितसुभगं दर्शितावर्तनाभे
निर्वन्द्यया यः पथि भवरसाभ्यन्तरः सन्निपत्य स्त्रीणामाद्यं प्रणयवचनं विभ्रमो हि प्रियेषु वेणीभूतप्रतनुसलिला सावतीत्यस्य सिन्धुः पाण्डुच्छाया तटरुहतरुभिंशिभिर्जरीर्णपर्णैः सौभाग्यं ते सुभगविरहावस्थया व्यञ्जयन्ति काश्यं येन त्यजति विधिना स त्वयिवोपपाद्यः प्राप्यावन्ति नुदयनकथा कोविदाग्रामवृद्धान् पूर्वदृष्टामनुसरपुरीं श्रीविशालां विशालां स्वल्पीभूते सुचरितफले स्वर्गिणां गां गतानां शेषैः पुण्यैः हितमिव दिवः कान्तिमत्खण्डमेकं दीर्घीकुर्वन् पटुमदकलं कूजितं सारसानां प्रत्यूषेषु स्फटितकमला मोदमैत्रीकषायः यत्र स्त्रीणां हरति सुरतग्लानि मंगानुकूलः क्षिप्रावातः प्रियतम एव प्रार्थनाचाटुकारः हारास्तरलगुटिकान् कोटिशः शङ्खसुक्तिः शस्पश्यामान्मरणकतमणीनुन्मयूखप्ररोरहान् दृष्ट्वा यस्यां विपणिरचितान् विद्रुमाणां च भङ्गान् संलक्ष्यन्ते सलिलनिधयस्तोयमात्रावशेषः प्रद्योतस्य प्रियदुहितरं वत्सराजोऽत्र जहरे हेमं तालद्रुमवनमभूदत्र तस्यैव राज्यः अत्रोदभ्रान्तः किल नलगिरिः स्तम्भमुत्पट्टाय दर्पात् दित्यागन्तून् रमयति जनो यत्र बन्धूनभिज्यः पत्रश्यामादिनकरहयस्पर्धिनो यत्र वाहा शैलोदग्रास्त्वमिव करिणो वृष्टिमन्तः प्रभेदात् योधाग्रण्यः प्रतिदशमुखं संयुगे तस्थिवांसः प्रत्यादिष्टाभरणरुचयश्चन्द्रहासव्रणाङ्कैः जालोद्गीढैरुपचितवपुः केशसंस्कारधूपै बन्धुप्रीत्या भवनशिखिभिर्दत्तन्नृत्योपहार हर्मेश्वस्याः कुसुमसुरभिष्वध्वखेदं नयेथा लक्ष्मीं पश्यन् ललितवनितापादरागाङ्कितेषु भर्तुकण्ठच्छविरितैः गणैः सादरं वीक्ष्यमाणः पुण्यं यायास्त्रिभुवनगिरोर्धाम चण्डीश्वरस्य धूतोद्यानं कुवलय रजोगन्धिर्भिर्गन्धवत्याः तोयक्रीडा निरतयुवती स्नानतिक्तैर्मरुद्भिः अप्यन्यस्मिन् जलधर महाकालमासाद्य काले स्थातव्यं ते नयनविषयं यावदत्येति भानुः कुर्वन् सन्ध्याबलिपटहतां शूलिना श्लाघनीयाम् आमन्द्राणां फलमविकलं लप्स्यसे गर्जितानां पादान्याशयिक्वडितरशनास्तत्र लीलावधूतैः रत्नच्छाया खचितबलिभिश्चामरैः क्लान्तहस्तः वेश्यात्वत्तो नखपदसुखान् प्राप्य वर्षाग्रबिन्दून् आमोक्ष्यन्ते त्वयि मधुकरश्रेणिदीर्घान् कटाक्षान् पश्चादुच्चैर्भुजतरुवनं मण्डले नाभिलीनः सान्ध्यं तेजः प्रतिनवज पापुष्परक्तं दधानः नित्यारम्भे हरपशुपतेराद्रनागाजिनेच्छां शान्थोदवेगतिस्तमितनयनं दृष्टभक्तिर्भावन्यः गच्छन्तीनां रमणवसितं योषितां तत्र नक्तं रुद्धालोके नरपतिपथे सूचिभेद्यस्तमोभिः सौदामन्या कनकनिशमस्निग्ध्यादर्शयोर्वि तोयोत्सर्गस्तनितमुखरो मास्म भूर्विक्लवास्तः तां कस्याञ्चित् भवनवल्लभौ सुप्तपारावतायां नीत्वा रात्रिं चिरविलसनात् खिन्नविद्युत्कलत्रः दृष्टे सूर्ये पुनरपि भवान् वाहदेदध्वशेषं मन्दायन्ते न खलु सुहृदामभ्युपेतार्थकृत्यः
तस्मिन् काले नयनशैलं योषितां खण्डितानां शान्तिं नेयं प्रणयभिरतो वर्त्मभानोत्स्त्यजासु प्रालेयास्त्रं कमलवदनात् सोऽपि हर्तुं नलिन्यः प्रत्यावृत्तिस्त्वयि कररुधिः स्यादनल्पाभ्यसूयः गम्भीरायाः पयसि सरितश्चेतसीव प्रसन्ने छायात्मापि प्रकृतिसुभगो लप्स्यते ते प्रवेशम् तस्मादस्याः कुमुदविशदान्यहर्षि त्वं न धैर्यान् मोघीकर्तुं चटुलसफरोर्दद्वनतप्रेक्षितानि तस्याः किञ्चित् करधृतमिव प्राप्तवानीरशाखं हृत्वा नीलं सलिलवशनं मुक्तरोधो नितम्बं प्रस्थानं ते कथमपि सखे लम्बमानस्य भावि ज्ञातास्वादो विवृतजघानां को विहातुं समर्थः त्वन्निष्यन्दोच्छवसितवसुधागन्धसम्पर्करम्यः स्रोतोरन्ध्रध्वनितसुभगं दन्तिभिः पीयमानः नीचैर्वास्यत्युपजगमेष्योर्देवपूर्वं गिरिं ते शीतो वायुः परिणमयिता काननो दुम्मराणां तत्र स्कन्दं नियतवसितं पुष्पमेघीकृतात्मा पुष्पासारैः स्नपयतु भवान् व्योमङ्गाजलार्दैः रक्षाहेतुर्न वशशिभृता वासवीनां चमूनाम् अत्यादित्यं हुतवहं मुखे संभृतं तद्धि तेजः ज्योतिर्लेखावलैगलितं यस्य बर्हं भवानी पुत्रप्रेम्णा कुवलयदलप्राप्य कर्णे करोति धौतापाङ्गं हर्षशिरुचा पावकेस्तं मयूरं पश्चादद्दिग्रहणगुरभिर्गर्जितैर्नर्तयेथः आराध्यनं सरवणभवं देवमुल्लङ्घिताध्वा सिद्धद्वन्द्वैज्जलकणभयाद्वीडिभिर्मुक्तमार्गः व्यालम्बेथासुरभितनयालम्भजां मानयिष्यन् स्रोतो मूर्ता भुवि परिणतां रन्ति देवस्य कीर्तिं त्वया दातुं जलमवनते सारिङ्गिणो वर्णचोरै तस्याः सिन्धो पृथवपि तनुं दूरभावात् प्रवाहं प्रेक्षिष्यन्ते गगनतनयो नूनवार्यदृष्टिः एकं मुक्तारगुणमिव भुवः स्थूलमध्येन्द्रनीलं तामुत्तीर्यव्रजपरिचितभ्रूलताविभ्रमाणां पक्ष्मोत्क्षेपादुपरिविलसत्कृष्णसारप्रभाणां कुन्दक्षेपानुगमधुकरश्रीमुषामात्मबिम्बं पात्रीकुर्वन् दशपुत्रवधूनेत्रकौतूहलानां ब्रह्मावर्तं जनपथमथ छायया गाहमानः क्षेत्रं क्षत्रप्रधनपिशुनं कौरवं तद्भजेथा राजान्यानां क्षितशरशतैर्यत्र गाण्डीवधन्वा धारापत्रैस्त्वमेव कमलानन्यभ्यवर्षन्मुखानि हित्वा हालामवितरसां रेवतीलोचनाङ्कां बन्धुप्रीत्या समरविमुखो लाङ्गलीयः शिशेवेः कृत्वा तासामभिगममपां सौम्य सारस्वतीनाम् अन्तः स्वध्वस्त्वमपि भविता वर्णमात्रेण कृष्णः तस्माद् गच्छेरनुकनखलं शैलराजावतीर्णां जहन्नो कन्यां सगरतनया स्वर्गासोपानपङ्क्तिं गौरीवक्तभ्रुकुटिरचनां यां विहस्येव फेनैः शम्भो केशग्रहणमकरोदिन्दुलग्नोर्मिहस्ता तस्याः पातुं स्वर्गज इव व्योम्नि पश्चार्धलम्बी त्वं चेदच्छस्फटिकविशदं तर्कयेस्तिर्गम्भः संसर्पन्त्या सपदि भवतः स्रोतशिच्छाययासौ स्यादस्थानोपगतयमुनाङ्कसङ्गमेवाभिनामा आसीनानां सुरभितिशीलं नाभिगन्धे मृगाणां तस्या एव भवमचलं प्राप्य गौरं तुषारैः वक्षस्यध्वस्रमविनयने तस्य शृङ्गे निषण्णः
शोभां शुभ्रतृनयनवृषोत्खातपङ्कोपमेयां तं चेदवायौ सरति सरलस्कन्धसङ्घट्टजन्मा बाधेतोल्काक्षपिच पितचमरी बालभारोदवाग्निः अर्हस्येनं समयेतुमलं वारिधाराहस्रहि आपन्नार्पितप्रशनमफला सम्पदो ह्युत्तमानां ये सरम्भोत् सर्पतनवसा स्वाङ्गभङ्गाय तस्मिन् मुक्ताध्वानं सपति सरभा लङ्घयेयुर्भवन्तं तान् कुर्वीथास्तुमूलकरवाकवृष्टिपातावकीर्णान् केवानस्युः परिभवपदं निष्फलारम्भयत्नः तत्र व्यक्तं दृश्यति चरणान्यासमर्धेन्दुमौलिः शश्वत्सिद्धैरुपचितबलिं भक्तिनम्रः परियः यस्मिन् दृष्टे कर्णवेगमादूधमुद्धूतपापः कल्पिष्यन्ते स्त्रीगणपदप्राप्यते श्रद्धधानः शब्दायन्ते मधुरमनिलैः कीचकः पूर्यमाणः संसक्ताभिस्त्रिपुरविजयो गीयते किन्नरीभिः निर्हादस्ते मृज इव चेत् कन्दरेषु ध्वनि स्यात् सङ्गीतार्थो ननु पशुपतेस्तत्र भावी समग्रः प्रालेयाद्रेरुपतटमतिक्रम्य तांस्तान् विशेषान् हंसद्वारं भृगुपति यशोवर्त्म यत्क्रौञ्चरन्ध्रं तेनोदीचिं दिशमनुसरेस्तियर्गायामशोभि श्यामः पादो बलिनियमनाभ्युद्यतस्यैव विष्णोः गत्वा चोधं दशमुखभुजोच्छ्वासितप्रस्थसन्धे कैलासश्च त्रिदशवनिता दर्पणस्यातिथिस्यः शृङ्गोच्छायै कुमुदविशदैर्यो वितत्य स्थितं खं राशीभूतप्रतिदिनमिव त्र्यम्बकस्याट्टहासः उत्पश्यामि त्वयि तटगते स्निग्धं भिन्नाञ्जनाभे सद्यः कृतिद्वविरददशनच्छेदगौरस्य तस्य शोभामध्ये स्तमितनयनप्रेक्षणीयां भवित्रीम् अंसनस्ते सति हलभृतो मेचके वासवीव हित्वा तस्मिन् भुजगवलयं शम्भुना दत्तहस्ता क्रीडाशैले यदि च विचरेत् पादचारेण गौरी भङ्गी भक्त्या विरचितवपुः स्तम्भितान्तर्जलौघ शोभानत्वं कुरुमणितटारोहणायाग्रयायि तत्रावश्यं वलयकुलिशोदघट्टनोद्गीडतोऽयं नेष्यन्ति त्वां सुरयुवतयो यन्त्रधारा गृहीत्वं ताभ्यो मोक्षस्तव यदि सखे घर्मलब्धस्य न स्यात् क्रीडालोलाश्रवणपरशैर्गर्जितैर्भायस्तेस्तः हेमाम्भोजप्रशविसलिलं मानस्याददानः कुर्वन् कामं क्षणमुखपटप्रीतिमयैरावतस्य धुन्वन् कल्पद्रुमकिशलयान्यशुकानिव वातैः नानाचेष्टैर्जलदललितैर्विनिवेश्येस्तं नगेन्द्रं तस्योत्सङ्गे प्रणयेन इव स्रस्तगङ्गादुकूलां न त्वं दृष्ट्वा न पुनरलकां यास्यसे कामचारिन् यावः काले वहति सलिलोद्गारमुच्चैर्विमान भुक्ता जालगृतमलकं कामिनीवाभ्रवृन्दम् इति पूर्वमेघ।